तो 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 तो

ओम मंगलाय नमः तारय मंगल मंगलीय श्री तन्वा काल में बने कंपड़े गोविंद तारयनी नमस्तुते तारयनी नमस्तुते ओ कूल भूल कहत विपुरैया नवदेव गति माही श्री नारायण भजला ओम क्या निकाल सकता पाहीं क्या क्या मताइज ेवन्दनम् ॐ स्तुतायामरता प्रचोदयन्तानि पावमादेन्द्रियानाम् आयुः प्राणम् प्रजलम् प्रचतुम् एकेन्द्रविणम् ब्रह्मवर्तत त्वाोकम् देवनान्ते आत्मवन्दनम् आश्ले व्यसितम् अतः द्रो Yeah. <laughs>

गुररेय गजो दीवरी प्रियो नचोदया स्वाह इदंम गायत्री इन नमोदि गुरो दीवी प्रियाोदया स्वाह इदंम गायत्री इनम दया स्वाह इदंम गायत्री इनम सवितुर्वरेण्यम् भगो देवस्य धीमहियो दे दे यो, यो नः प्रचोदया स्वाहा इदं गायत्री इदं न भवन्तो भोर्भोः स्वः सवितुर्वरेण्यं भगो देवस्य धीमहियो दे दे यो, यो नः प्रचो

स्वाहा इदम् गायत्रे इदम् न मम ओ भोर्भुमः स्वः कृतवितुर्वरेण्यम् स्वर्गो देवस्य धीमहि यो यो नः प्रचोदय स्वाहा इदम् गायत्रे इदम् न न्तापि चाकसिः मा रुद्राण्ये स्वायदम् मारुद्राण्य इदम् नम ओमिन्द्राया हि दियेषिता विप्रजत सुखावत उपब्रह्माणि वागतः मा ब्रह्माण्ये मा ब्रह्माण्य इदम् नम ॐ नमोऽस्तु सर्पेभ्यो एके च पृथिवे मनो ए अन्तरिक्षे ए दिवितेभ्यः सर्पेभ्यो स्वायदम् सर्वेभ्यो इदम् नम स्तुस्पते प्रति जानीहि अस्मान् स्वावेशो यनमिवो भवानः यतवे यतेमहे प्रति तन्नो दुषस्वसन्नो भवधिपदेशं चतुष्पदे स्वाहायुम् वास्तुपुरुषायम् वास्तोस्पते प्रति जानीहि अस्मान् यनमिवो भवानः यतवे महे प्रति तन्नो जुषस्वसन्नो भवधिपदेशं चतुष्पदे नमः ॐ वास्तोस्पते वास्तो प्रतिज्ञानिहि अस्मान् स्वावेशो यन्मिवो भवानः यत् दम दम ओम पृथिव्याय अपागमेताम श्रीनती ओं भौ स्वाहाय भूमि बुद्ध स्वाग् प्रतिजागृहत मिष्ठापूर्ते सकतामय सेतरस्म विश्वधेरायजमान सीदत ओं बुधाए स्वाहायजा नमः बृहस्पते यति यदर्यो अतर्यो अर्हामधिकविभाति क्रतुमज्जनेषु यदि नयसमृत प्रजान्तकस्मासु द्रविणपदेहि चित्रम् उपयाङ्गृहितो बृहस्पते त्वेषते योगिर्बृहस्पते त्वम् बृहस्पतयेनाथपरिसुपशम् ब्रह्मणा व्यपितक्षत्रम् पयः शौमं प्रजापतिः कृतेन सत्यमिन्द्रियम् विपानवं शुभ्रमन्धस्य इन्द्रस्य मिदम् पयो अमृतम् मधुः ॐ शुक्राय स्वाहाय लक्षुकाय वन्दम ॐ शन्नो देवी न वेष्टय ब्राह्मणा वन्दमानः तदा शास्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्यरुषभ्वम् समान आयुः ब्रह्मो शिवं वरुणाय स्वाहायम् वरुणायम् नमः या वाङ्कशामधुमद्यसोमुतावती तया यज्ञम् विमिक्षताम उपयामगृहीतो विश्वाभ्याम् त्वेषते यो निर्मार्गीभ्याम् तमाकाशाय जं नमः <mí> हातिवेद सनपर्षति दुर्गाणि विस्मानादेव सिन्तु दुर्गात्यग्निहि मा दुर्गाय स्वाहाय मा दुर्गाय गं नौमहि पृथविजन एवं चामं पृथ्वे स्वाहाय न कृत्वे गङ्ग गुणस्य विद्वादेवस्य हेरणशिष्टाः यदिष्टौ महिनतमसौ सु विश्वादेशासि प्रमु प्रमुख्यस्मतौ भग्नहे स्वाहाय गर्भधमा त्वमजासि गर्भधम् ॐ गं गणपतये स्वाहादं गणनि पते नयङ्गौ कृष्णीरकृमिदशनमातरं पुरः पितरं च भयं समं गौरे स्वाहादं गौरेदं ब्रह्म ज्ञानं प्रथमं पुरस्तादिसिमितसुरचुवेनावहस बुद्ध्यायुपमायस्य विष्णाः सतस्य यो निमसतस्य विवहो ब्रह्मणे स्वाहाय ब्रह्मणे गङ्गमृतं विष्णुविज मुडमस्य पागवं सुरे स्वाहाय विष्णवे गन्तं नमस्ते युब्रह्मण्यमुतोत वैश्व नमः बाहुव्यामुततये नमः ॐ रुद्राय स्वाहा रुद्राय गन्तमः गायत्री त्रिष्टौ जगत्य अनुष्टोपपत्त्या सह गुहुतोष्णेहापुप्सु चिभिः शम्यन्तो त्वामागाय

the sea along दर्शयामि प्रस अहं वैश्वानरो भूत्वा देह प्राणिनां देहमाश्रित प्राणापानसमायुक्तः पचान्यं चतुर्विदपोरोच शुक्रसनिलाभुखेत सर्वे ग्रहशान्तिकरा भवन्तु गन्धाक्षतम् पुष्पम् नैवेद्यम् समर्पयामि